वदामि सत्यं वच्मि अवत्वं मां शिष्यम् अव पश्चातात् अव पुरस्तात् अव उत्तरातात् अव दक्षिणातात् अव चौर्धवातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगतं ततो जायते सर्वं जगतं तद्विष्टिष्ठति सर्वं जगतं तैलयमेष्यति सर्वं जगतं तैप्रतीति त्वं भूमिरापो नलो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्य नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्तं विष्णोस्तं रुद्रास्तं इन्द्रास्तं अग्निस्तं वायुस्तं सूर्यास्तं चन्द्रमास्तं ब्रह्म भूर्भुवस्वरं गणाधिं पर्वमुच्चार्य वर्णाधिं तदनन्तरम् अनुस्वारः परतरः अर्धेन तुलसितं तारेण रुद्धम् एतत्त्वम् अनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वारः शान्तयरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकर्षिः नक्षत्रगायत्री छन्दः श्रीमन्महागणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमअङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पं कर्णकं रक्तवाससं रक्तगन्धानुलेप्तं गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमुच्यतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषत्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम ज्ञानिनामपि एतांसि देवे भगवतिः सा बलादाकृष्यमोहाय महामाया प्रयच्छति दुर्गे स्मृता हरसिद्धेतिमशेषजन्तुः स्वस्तिः स्मृता मतिमतीव शुभां ददाति दारिद्र्य दुःखमयहारिणी कात्मदन्या सर्वोपकारकरणाय सदा प्रचित्ता सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते शरणागतदीनार्थ परित्राणपरायणे समन्विते भयभ्यस्त्राहिनो देवे दुर्गे देवी नमोऽस्तुते रोगानशेषानमहर्षि तुष्टा रुष्टा तुकामान् सकलान् अभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताय श्रयतां प्रयान्ति सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मदद्वैरीणिना ॐ ऐं ह्रीं क्लीं चामुण्डायै विद्ये ॐ गौं भौं क्लीं जौं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विद्ये ज्वल हं सां लां क्षं फट् स्वाहा नमस्ते रुद्ररूपिण्ये नमस्ते मधुमर्दिने नमः कैटभारिण्ये नमस्ते महिषातिने नमस्ते शम्भहस्ते च निशुम्भासुरघातिने जाग्रतं हि महादेवे जपं सिद्धं कुरुष्व मे ओंकारि सृष्टिरूपाये लिङ्गारि प्रतिपालिका लिङ्गारि कामरूपिण्ये बीजरूपे नमोऽस्तुते चामुण्डा चण्डघाती च जैकारि वरदायिनी विच्चे च भयदानित्यं नमस्ते मन्त्ररूपिणी मां ह्रीं ॐ दक्षिणे मां ह्रीं ॐ भागदेश्वरी क्रां ह्रीं क्रों कालिका देवी शां
भवन्नीते नमो नमः आं कां चां टां तां वां क्यां शां वें दो ऐं क्लीं हां शां दिजात्रं दिजात्रं त्रोट त्रोट दिक्तं कुरु कुरु स्वाहा वां क्लीं ॐ पार्वती पूर्णा हां क्लीं ॐ हेचले तथा सां श्रीं सों सप्तशती देव्या मन्त्रसिद्धिं करोष्व मे जय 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 जगदम्बे ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रं श्रीसद्गुरुं नमामि ॐ हिरण्यवर्णां धरणीं सवर्णमदस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महाबलं तामावः जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विद्येयं कामश्वं पुरुषाणाम् अश्वपरमां तदमध्याम् अस्ति नानां प्रबोधिनीं श्रियं देवी मोहवे श्रीमां देवी जुषदां कांसोऽस्मितां हिरण्यं प्राकारां मात्रां ज्वलन्तीं प्रप्तां तर्पयन्तीं पदमेसितां पद्मवर्णां तां विलोपहते श्रियां चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोके देवजुष्टां उदारां तां पद्मदेवीं शरणमां प्रपद्ये और लक्ष्मी मे नक्षत्रां तां प्रणये आदित्यवर्णे तपसो विजातो वनस्पतिस्तव वर्षोदबिल्वा तस्य फलानि तपसानुदत्तो मायास्थगायाश्च मायावलक्ष्मिनी वैतमां देवसखा कीर्तिश्च मणिनासा प्रातर्भोगो सुराष्ट्रेऽस्मिन् कीर्तिं प्रत्यक्तदात्मे षड्विभासां फलां ज्येष्ठां अलक्ष्मीं आश्रयाम्यहम् लौकिकसमृद्धिं च सर्वान् निर्ममेकः धनद्वारां दुराकर्षां नित्यपुष्टां करिष्यणे ईश्वरेण सर्वभूतानां ताभिलोपहमेत्य मनसः कामकामोऽग्निं वाचा सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रेष्ठैकाम्यशः तन्मेन प्रजाभूता मयि सम्भवकर्तम श्रियं वासय मे कुले मातरं पद्ममालिने आकाशजं स्निग्धानि चक्लिकावसमे गृहे निजं देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करीं पुष्टिं पिङ्गलां पद्ममालिने चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मातः आर्द्रां जलकर्णीं यष्टिं सुवर्णां जीवमालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मातः तामावः जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभुतं कामो दास्वश्वानविद्येयं पुरुषाणां यः शुचि प्रेतो भूत्वा सूर्यादाशमन्वा सूक्तं पञ्चदशर्षं च श्रीकामः सततं जपेत् ॐ श्रीमते लक्ष्मी च वन्द्यामहोरात्रि आरुष्मे नक्षत्राणि रूपमश्विनो व्यातं ईशन्निकाणां गोमयिकानां सर्वलोकं महिकानाम् शंकर महाराज की जय श्री भूमिपति दादा की जय श्री हरिहर भोले भगवान की जय श्री महागणदेव सचेत दरबार की जय खड़ाल छत्र की जय नमः पार्वती पतये हर हर महादेव श्री विजयामणि गौ माता की जय श्री नर्मदा मैया की जय सत्या
ओम माल्यादेवी सुगंधिनी मादेव्यानि मया प्रभो मया नितानि पुष्पाणि प्रियतां परमेश्वरी पुष्पमालां समर्पयामि। ओम माल्यादेवी ओम नमः श्री धन्वंशं श्रेष्ठं गौः समवर्तकं मध्यं